एतावता किमुक्तं नाम अखिलान्यपि प्रमाणानि तर्कं विना न जीवन्ति इत्युक्तं। तत्र प्रत्यक्षस्थले तर्कस्य उपयोगः कः इत्युक्तम्। इदानीं शाब्दे कथम् इत्युच्यते। एवं शाब्देऽपि भ्रूमः अध्ययनविधिरेव तावत् यदि स्वर्गफलं स्यात् तर्हि दृष्टार्थत्वे सम्भवति अदृष्टग्रहणात् गौरवं स्यात् इति तर्कानुग्रहेण अर्थज्ञानफलबोधको भवति इति। नाम अध्ययनविधौ स्वर्गफलत्वं तर्केणैव निश्चीयते इति। कथमित्युक्ते दृष्टफलकत्वे नाम दृष्टार्थत्वे सम्भवति अदृष्टकल्पनायाः अन्याय्यादिति नाम गौरवात् इत्याशयः। तर्हि तेन दृष्टार्थत्वे सम्भवति अदृष्टग्रहणात् गौरवं अदृष्टग्रहणे गौरवं स्यात् इति स्वर्गफलत्वं स्वर्गार्थत्वं न तथा न अन्यथा उच्यते मया। अर्थज्ञानरूपदृष्टफले सम्भवति सति स्वर्गफलत्वं कल्प्यते इति अन्याय्यं स्यात् इत्येव खलु। तथैव तत्र एवं सम्भवति दृष्टफलकत्वे अर्थज्ञानफलकत्वे स्वर्गफलकत्वं कल्पनम् अन्याय्यम् इति आलोच्यैव खलु तत्र वाक्यार्थनिर्णयः कर्तव्यः। तर्हि सर्वत्र वाक्यार्थनिर्णयस्तु तर्केणैव कर्तव्यः क्रियते सन्देहे सति। तादृशान् बहुविधान् तर्कान् प्रदर्शयितुमेव समग्रं मीमांसाशास्त्रमेव प्रवृत्तमस्ति इति। तत्र सोमेने जयता इत्यत्र यदि विशिष्टविधिर्नाङ्गीक्रियेत तर्हि वाक्यभेदः स्यात् तर्कः एव। एवं विधान् तर्कान् प्रदर्शयितुमेव समग्रं मीमांसाशास्त्रं प्रवर्तते इति। तर्हि तस्य सर्वस्य तर्कस्य कुत्र उपयोगः? निर्णयात्मकशाब्दबोधजनने एव। तदेव अध्ययनविधिरेव तावत् यदि स्वर्गफलं स्यात् इत्युक्ते अदृष्टफलकं स्यात् तर्हि दृष्टार्थत्वे सम्भवति अदृष्टग्रहणात् गौरवं स्यात् इति तर्कानुग्रहेण अर्थज्ञानफलबोधको भवति। यदि अदृष्टद्वारकं फलम् अदृष्ट अद्वारकं फलम् इति द्वेधा। तत्र अदृष्ट अद्वारकस्य फलस्य कल्पना सम्भवे अदृष्टद्वारकं फलं न कल्पनीयम् इति। यदि अर्थज्ञानफलं स्यात् तर्हि विधिवैयर्थ्यं स्यात् इति प्रतिकूलतर्कश्च तत्र निरसनीयः। तदुपरि इदानीं दृष्टार्थत्वे सम्भवति अदृष्टग्रहणस्य अन्याय्यात् किम् अर्थज्ञानफलत्वं यदि अध्ययनविधेः कल्प्यते अन्याय्यत्वात् अदृष्टार्थग्रहणस्य अन्याय्यत्वात् इति वक्तव्यम्। ग्रहणस्य अन्याय्यत्वात् अर्थज्ञानफलत्वम् अध्ययनविधेः मास्तु इति तदुपरि तर्कः क्रियते चेत् तदेव किं वक्तुम् आरब्धमिति विस्मृतं। यदि अर्थज्ञानफलं स्यात् तर्हि विधिवैयर्थ्यं स्यात् इति तदुपरि तर्के प्रतिकूलतर्कः अस्ति चेत् नाम क्रियते चेत् तदुपरि किं वक्तव्यम् इत्युक्ते तस्य नियमविधित्वात् नाम अर्थज्ञान तद् किमर्थं तथा उक्तमिति न ज्ञायते। विधिवैयर्थ्यं न आपादयितुं शक्यते इति कृत्वा नियमविधित्वम् उक्तं वा? तद् आचार्यैः तथा उक्तं नाम विधिवैयर्थ्यापादने सति तत्र नियमविधित्वात् वैयर्थ्यं न भवति इति। तदेव किमपि नास्ति। यदि अर्थज्ञानफलकत्वम् उच्येत तर्हि पुनः शङ्का भवति विधिः व्यर्थः इति। यतोहि पठ्यते चेत् अर्थज्ञानं भवति इति तु वेदेन वक्तव्यं वा? नास्ति खलु। नास्ति। पठ्यते चेत् अध्ययने कृते अर्थज्ञानं भवति इति तु वेदेन किमर्थं वक्तव्यं? तर्हि विधिः व्यर्थः स्यात्। ओहो तर्हि नियमविधिः इति कृत्वा तथा किं कर्तव्यं? नियमविधिः इति स्वीकर्तव्यम्। नियमविधिः इति स्वीकर्तव्यं। तदानीं पुनः विधाने दोषो नास्ति। तत्र पाक्षिक अप्राप्तिशङ्कायां नियमविधिः इति उच्यते। तदेव
नाम अर्थज्ञानम् अनेकधा सम्पादयितुं शक्यम् इत्युक्ते अध्ययनेनैव अर्थज्ञानं पर्यन्तं फलं सम्पादयेत् इत्येवम् अध्ययननियमः क्रियते। एतदर्थं विधिः सार्थको भवति इति वक्तव्यम् इति। अध्ययनविधिः नियमविधिः इति। सः नियमविधिरेव, यतः अतएव मानान्तरेण प्राप्तस्यैव विधानं क्रियते इति अवघातविधिवदेव। स्वर्गार्थत्वं यदि स्यात् तर्हि अपूर्वविधिः। एवं पूर्वपक्षे तु अपूर्वविधिः, सिद्धान्ते नियमविधिः। तर्हि अध्ययनविधिस्थले तर्कस्य उपयोगः वर्तते इत्युक्तम्। इदानीं तदुपरि इति न, तथा उपनीयतु यः शिष्यं वेदमध्यापयेत् द्विजः सकल्पं सरहस्यं च तमाचार्यं प्रचक्षते इति स्मृतिः। तत्र प्राभाकरमते इयं स्मृतिः अध्यापनविधिः इत्युक्तम्। इत्युक्ते अध्ययने विधिर्नास्ति इति तेषां मतम् इति खलु प्राभाकरमते। अध्ययने विधिरेव नास्ति, अर्थात् प्राप्यते। एवम् अध्यापने विधिर्वर्तते। तत्र इदानीम् अध्ययनस्य अध्यापनस्य अङ्गं भवति अध्ययनमिति कृत्वा अध्ययने विधिर्नास्ति इति तेषां मतम्। अध्यापने अध्यापनं कुत्र विधीयते इत्युक्ते अत्र इत्युक्ते उपनीयतु यः शिष्यं वेदमध्यापयेत् द्विजः सकल्पं सरहस्यं च तमाचार्यं प्रचक्षते इति स्मृत्या अध्यापनं विधीयते इति। कथम् इत्युक्ते शिष्यम् उपनीय वेदमध्यापयेत् इत्युच्यते खलु। तर्हि तत्र अध्यापकं प्रति विधिः, अध्यापनविधिः। एवं वेदमध्यापयेत् इति आचार्यं प्रति विधीयते इति प्राभाकरमतं। तथा नास्ति। अत्र अध्यापनविधिः इति वक्तुं न शक्यते। अनुवाद्यांशे एव इदं नाम वेदमध्यापयेत् यः शिष्यम् उपनीय वेदमध्यापयेत् द्विजः इति अनुवाद्यांशे वर्तते। तस्य विधित्वं न सम्भवति इति, प्रामाण्यं न सम्भवति। आचार्यलक्षणं तावदेव इति। आचार्यलक्षणं विधीयते अनेन वाक्येन। एवम् आचार्यलक्षणं विधीयते। अयमेव आचार्यस्य असाधारणो धर्मः इत्येव वाक्यतात्पर्यम्। मनुस्मृतिवाक्यं तस्य तात्पर्यम्। तदेव उच्यते। यदि अध्यापनविधिः स्यात् तर्हि तु यो द्विजस्तमाचार्यं प्रचक्षते, उपनीयतु इत्यत्र तु यो द्विजः तमाचार्यं प्रचक्षते इत्यंशेन एकवाक्यता न स्यात् इति। यः शिष्यम् उपनीय वेदमध्यापयेत् द्विजः तस्य इदानीं सः तम् आचार्यं प्रचक्षते इत्युच्यते। तर्हि यत्तत् शब्दयोः समानाधिकरण्यम् एकवाक्यता न स्यात् इति। इति कृत्वा तर्केण आचार्यलक्षणपरता निश्चीयते अस्याः स्मृतेः। एवमेव तथा अक्ता शर्करा उपदधाति इत्यत्र यदि घृतेन अञ्जनं न स्यात् तर्हि तेजो वै घृतम् इति वाक्यशेषो विरुध्येत इति तर्कात् घृताञ्जनपरता साध्यते इति। नाम अक्ता शर्करा उपदधाति इत्यत्र तत्र किं विधीयते इति न ज्ञायते। नाम अञ्जनम् अङ्गत्वेन चयनप्रकरणे चयनम् इष्टकाभिः अग्निचयनं क्रियते। तत्र किं शर्करा इति शब्देन पाषाणखण्डः उच्यते। तत्र अक्ताः इत्युक्ते अञ्जनम् इति विधीयते। अञ्जनम् इत्युक्ते तत्र लेपनम्। एवं तर्हि अत्र अञ्जनं विधीयते इत्येव खलु। इत्येव। तर्हि केन द्रव्येण इति संशयो भवति। एवं तद् वाक्यशेषे नाम तेजो वै घृतमिति वाक्यशेषे नाम घृतेन अञ्जनं कर्तव्यम् इति उक्तमस्ति इति कृत्वा अत्र अञ्जनं कर्तव्यमिति नोक्तं। नाम तेजो वै घृतमिति तत्र घृतेन अञ्जनं कर्तव्यम् इति वाक्यशेषस्य अर्थो नास्ति। तथा नास्ति। तथापि कथं लभ्यते? नाम वाक्यशेषः घृतस्य स्तुतिं करोति। एवं तेजो वै घृतं घृतस्य स्तुतिं करोति।
यत् विधीयते तस्य खलु स्तुतिरपेक्षते। एवं तस्मात् घृतस्य स्तुतिः व्यर्था सति घृतस्य विधेयत्वं सूचयति। यदि घृतस्य अत्र विधेयत्वं न स्यात् तर्हि घृतस्य स्तुतिः अनुपपन्ना स्यात् वाक्यशेषे। अयं तर्कः। तर्हि अस्माकं तु अञ्जनं कर्तव्यम् इति यदा विधीयते, अञ्जनम् इति कश्चित् संस्कारः कर्तव्यः इति यदा ज्ञायते, अञ्जनं केन द्रव्येण कर्तव्यम् इति न ज्ञायते, तस्यां दशायां किं भवति? यदि विशिष्य किमपि विधिर्नास्ति तर्हि यद्यद् अञ्जनसाधनं भवितुमर्हति तेन येन केनापि द्रव्येण, इत्युक्ते द्रवद्रव्येण इति ज्ञायते। कठिनद्रव्येण अञ्जनं कर्तुं न शक्यते। द्रवद्रव्यं यत्किमपि भवतु इति अनियमेन यत्किञ्चित् द्रव्ये प्राप्ते वाक्यशेषेण स्तुति क्रियते घृतस्य, तेन ज्ञायते अत्र घृतस्य एव विशेष्य विवक्षा वर्तते, अन्यथा घृतस्य स्तुतिः न क्रियेत। अयं तर्कः यदा बुद्धौ आगच्छति तदानीं घृतेन अञ्जनं कर्तव्यम् इति वाक्यार्थः लभ्यते। अत्र तर्हि अक्ता शर्करा उपदधाति इत्यनेन अञ्जनं विधीयते। तच्च अञ्जनं कथं कर्तव्यम् इति तु न प्राप्तं। तदानीं तेजो वै घृतमिति घृतस्य वाक्यशेषेण किं स्तुति क्रियते इति दृश्यते। तर्हि अत्र अञ्जनं घृतेन कर्तव्यम् इति तर्केण निश्चीयते इति। यदि नाम किं कथं तर्कस्य आकारः एवं स्यात् खलु, यदि घृते यद्यत्र घृतं न विधीयेत तर्हि घृतस्य स्तुतिः अनुपपन्ना स्यात्। अक्ता शर्करा उपदधाति इत्यत्र यदि घृतेन अञ्जनं न स्यात् तर्हि तेजो वै घृतमिति वाक्यशेषो विरुध्येत इति तर्कात् घृताञ्जनपरता साध्यते इति। एवं सर्वत्र तर्कौघैरर्थाभासनिरासतः वाक्यार्थस्थापनी सर्वा मीमांसा तर्करूपिणी। सर्वापि मीमांसा तर्करूपिणी एव इति। कथं तर्कौघैः नाम तर्कसमूहेन अर्थाभासनिरासतः अर्थाभासस्य निरसनेन वाक्यार्थस्य स्थापनं करोति मीमांसा इति। एवं सर्वत्र तर्कौघैरर्थाभासनिरासतः न श्रूयते वा? श्रूयते खलु? तर्हि एवं सर्वत्र तर्कौघैरर्थाभासनिरासतः वाक्यार्थस्थापनी सर्वा मीमांसा तर्करूपिणी इति। सर्वापि मीमांसा तर्करूपिणी एव इत्युक्तम्। उक्तं च मनुना आर्षं धर्मोपदेशं च वेदशास्त्रविरोधिना यस्तर्केण अनुसन्धत्ते स धर्मं वेद नेतरः। आर्षं धर्मोपदेशं च, आर्षम् इत्यनेन वेदः उच्यते, धर्मोपदेशः इत्यनेन स्मृतिरुच्यते। तर्हि आर्षं धर्मोपदेशं च वेदशास्त्र अविरोधिना यस्तर्केण अनुसन्धत्ते। यः वेदशास्त्राविरोधिना तर्केण इत्युक्ते मीमांसा रूपतर्केण यः अनुसन्धत्ते सः धर्मं वेद, स एव धर्मं जानाति, नेतरः अन्यस्य नाम समीचीनज्ञानं न भवति इति। तस्य यथार्थज्ञानं वेदशास्त्रात् अथवा धर्मज्ञानं कस्य भवति इत्युक्ते यः वेदशास्त्राविरोधिना तर्केण शास्त्रमनुसन्धत्ते तस्यैव धर्मज्ञानं भवति, एवं भवति इति। एवं उपमान अर्थापत्त्यभावेष्वपि तत्र तर्कापेक्षणम् ऊहितव्यम् इति। एवमेव सर्वत्र किं सर्वेष्वपि प्रमाणेषु तर्कस्य उपयोगः वर्तते। तस्मात् सर्वप्रमाणानां तर्कोऽनुग्राहकस्थितः साध्ये विपर्ययाशङ्का विच्छेदस्तदनुग्रहः। तस्मात् सर्वप्रमाणानां तर्कानुग्रहः स्थितः, तर्कः अनुग्राहकः भवति इति। सर्वप्रमाणानां तत्र अनुमानस्थले
कथम् इत्युच्यते साध्ये विपर्ययाशङ्का तदनुग्रहः इति अनुमितौ साध्ये विपर्ययाशङ्का भवति साध्ये विपर्ययाशङ्का इत्युक्ते साध्याभावः स्यात् इति आशङ्का भवितुमर्हति तस्य विच्छेदकः भवति अथवा तस्य विच्छेद अनुग्राहकः भवति तर्कः इति साध्ये विपर्ययाशङ्का विच्छेदस्तदनुग्रहः इति अस्याविज्ञाततत्त्वार्थ संदिग्धो विषयो मतः हेतुरारोपितं लिङ्गं फलं तत्त्वार्थनिर्णयः इति अस्य तर्कस्य अविज्ञाततत्त्वः अर्थः संदिग्धः विषयः मतः तर्कस्य कः विषयः भवति इत्युक्ते अविज्ञाततत्त्वः संदिग्धः यः अर्थः अविज्ञाततत्त्वः इत्युक्ते तद्विषयक यथार्थज्ञानं नास्ति इति तत्त्वम् अविज्ञातमस्ति संदिग्धं वर्तते इति आशयः उभयमपि समानार्थबोधः संदिग्धं भवति अर्थः संदिग्धः यः अर्थः संदिग्धः अविज्ञाततत्त्वः भवति सः अर्थः अस्य तर्कस्य विषयः भवति हेतुरारोपितं लिङ्गं फलं तत्त्वार्थनिर्णयः तत्र आरोपितं लिङ्गम् एव हेतुः इति निर्णये नाम तत्त्वार्थनिर्णये कः हेतुः भवति इत्युक्ते आरोपितं लिङ्गं वस्तुतः इदानीं नाम यदि किं पर्वतो धूमाभावान् वन्यभावात् इति तर्केण नाम अनुमानस्य आकारः एवं भवति खलु तर्हि तत्र वन्यभावस्य वस्तुगत्या वन्यभावः तत्र नास्ति इति कृत्वैव वन्यभावस्य आरोपितं लिङ्गत्वं न तु वस्तुगत्या तत्र वर्तते इति कृत्वा आरोपितं लिङ्गमेव तत्र हेतुः इति नाम निर्णये फलं किं तर्कस्य तत्त्वार्थनिर्णयः इति तत्र किं धूमः वर्तते इति निर्णयेन किं भवति वह्निरस्ति इति निर्णयः भवति इति अथवा व्याप्तिनिश्चयो भवति इति वा वक्तुं शक्यते तदेवं तत्त्वसिद्ध्यर्थम् अन्यथानिष्टवर्णने असदारोप तत्साधनपरम्परा इति तदेवं तत्त्वसिद्ध्यर्थम् इदानीं नाम यदि वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात् इति तर्कस्य विषये उक्तं तदुपरि यदि तर्कः क्रियते तर्हि तत्त्वसिद्ध्यर्थम् इति न तदुपरि तर्के कृते तत्र किं वक्तव्यम् अनिष्टापत्तिः स्यात् इति तत्त्वनिर्णयो न स्यात् न तथा न धूमः तदुपरि तर्के कृते नाम धूमः अस्तु वह्निर्मास्तु इति तर्के कृते तथा सति धूमस्य वह्निजन्यत्वं न स्यात् इति तर्कः वक्तव्यः तदुपरि तर्के कृते खलु निग्रहस्थानं भवति इदानीं किमुच्यते नाम प्रथमस्य तर्कस्य उपरि तर्के कृते इत्युक्ते यदि वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात् इति तर्कस्य उपरि वह्निर्मास्तु धूमः अस्तु इति तर्के अस्तु इत्युच्यते चेत् तत्र किं वक्तव्यम् अनिष्टवर्णनं कर्तव्यम् अथवा अनिष्टापत्तिः स्यात् इति किम् अनिष्टापत्तिः धूमस्य वह्निजन्यत्वं न स्यात् इति तदुपरि अपि एवं क्रियते तर्कः क्रियते चेत् तत् नाम यावत्पर्यन्तम् अनिष्टप्रसङ्गः न भवति तावत्पर्यन्तम् एवं परम्परा गच्छति इति तर्कस्य परम्परा गच्छति इति तदेवं तत्त्वसिद्ध्यर्थम् अन्यथा अनिष्टवर्णने तत्त्वसिद्ध्यर्थं वा अथवा अनिष्टवर्णनार्थं वा इति प्रसरत्यसदारोप तत्साधनपरम्परा असदारोप नाम इदानीं तत्र विद्यमान धूमः तत्र वर्तते तथापि धूमाभावः स्यादित्येव आरोपः क्रियते खलु असतः एव आरोपः क्रियते इदानीं तदुपरि तर्के कृते तदुपरि असदारोपः कर्तव्यः एवं स्यात् एवं नाम कारणत्वं न स्यात् इति वस्तुगत्या कारणत्वमस्ति तर्हि एवम् असदारोपेण तत्साधनपरम्परा यावत्पर्यन्तम् अनिष्टापत्तिर्न भवति तावत्पर्यन्तम् एवं परम्परा गच्छति प्रसरति इति तत्र च आरोपवादेपि सिद्धान्तत्वभ्रमः क्वचित् वेदश्चेदीश्वराधीनस्तर्हि ईशोऽपि न सिद्ध्यति इति नाम तर्कस्थले कदाचित् केषाञ्चित् किं भवति
इदानीं यदि वह्निर्न स्यात् तर्हि धूमोऽपि न स्यादिति यथा उच्यते तर्हि धूमाभावः अस्तु वन्यभावः अस्तु एवं रीत्या नाम तत् अस्माकं सिद्धान्त एवमेव इति भ्रमः केषाञ्चित् भवति सर्वत्र इति न कुत्रचित् इति तदर्थम् उदाहरणम् उच्यते वेदश्चेद् ईश्वराधीनस्तर्हि ईशोऽपि न सिद्ध्यति इति अनुमानं नाम वेदः ईश्वराधीनो नास्ति नाम ईश्वरजन्यो नास्ति कुतः ईश्वरस्य वेदाधीनत्वात् इत्युक्ते वेदेनैव वेद नाम कथं निश्चीयते ईश्वरः एवम् अन्योन्याश्रयः इति ईश्वरः वर्तते इति कथं निश्चीयते वेदेन वेदस्य इदानीं पुनः ईश्वराधीनत्वमिति उच्यते चेत् अन्योन्याश्रयः स्यात् तर्हि अस्माभिः इत्युक्ते मीमांसकैः एवं तर्कः क्रियते किं वेदश्चेत् ईश्वराधीनः स्यात् तर्हि ईशोऽपि न सिद्ध्यति इति ईश्वरः न स्यात् इति वेदः यदि ईश्वराधीनः स्यात् तर्हि ईश्वरः न स्यात् इति तर्कप्रयोगः अस्माभिः क्रियते तर्हि एवं तर्कं श्रुत्वा केषाञ्चित् एवं भ्रमः भवति किम् ईश्वरः नास्ति इत्येव अस्माकं सिद्धान्तः इति ईश्वरः न स्यादिति अस्माभिः आरोपः क्रियते यदि वेदः ईश्वराधीनः स्यात् तर्हि ईश्वरो न स्यात् इत्युक्ते ईश्वरः नास्ति इति अस्माकं मतम् इति केषाञ्चित् भ्रमः वस्तुगत्या अस्माभिः तथा नोक्तं वेद नाम एवं रीत्या यदि ईश्वरः सिद्ध्यति नाम एवम् अनुमानेन ईश्वरः सिद्ध्यति इति यद्युज्यते तर्हि ईश्वरः न सिद्ध्यति इत्येव अस्माकम् आशयः ईश्वरः एव नास्ति इति अभिप्रायो नास्ति इति तर्हि एवं रीत्या सिद्धान्तत्वभ्रमः केषाञ्चित् अस्ति इत्युच्यते तत्र च आरोपवादेपि आरोपांशे अस्माकं सिद्धान्ते एव अयम् इति केषाञ्चित् भ्रमः तत्र च आरोपवादेपि सिद्धान्तत्वभ्रमः क्वचित् वेदश्चेद् ईश्वराधीनस्तर्हि ईशोऽपि न सिद्ध्यति इत्युक्तौ ईश्वराभावसिद्धान्त इति मन्यते एवमुच्यते चेत् एवं तर्के कृते ईश्वराभावः अस्माकं सिद्धान्तः इति केचित् क्वचित् मन्यते इदानीं तत्र इतोपि तर्कस्थले एव इतोपि दोषः नाम असम्भाव्यस्य च आरोपात् असन्तोषः क्वचित् भवेत् असम्भाव्यस्य आरोपे सति असन्तोषः भवति केषाञ्चित् इति असन्तोषः इत्युक्ते एवम् अयं तर्कः समीचीनः नास्ति इति सन्तोषो नास्ति इति केषाञ्चित् असन्तोषः भवति इति कुत्र इत्युक्ते नाम परमाणुस्थले परमाणुः नाम अपकर्षस्य इत्युक्ते तदपेक्षया अवयवपरम्परा न गच्छेत् इति कृत्वा परमाणु स्थगनं क्रियते नाम परमाणोः नित्यत्वं स्वीक्रियते खलु परिमाणतारतम्यस्य स्थगनं परमाणु क्रियते कुतः इत्युक्ते अन्यथा किमुच्यते मेरुसर्षपयोर् एकपरिमाणवत्वं स्यात् इति साम्यं स्यात् इति अनन्तावयवत्वादिति इत्युच्यते खलु अत्र कः तर्कः इदानीं यदि परमाणु स्थगनं न स्यात् अवयवपरम्परायाः यदि परमाणु स्थगनं एवं परमाणु विश्रान्तिर्यदि न स्यात् तर्हि मेरुसर्षपयोः अनन्तावयवत्वात् समानत्वं स्यात् समानपरिमाणवत्वं स्यादिति तर्कः क्रियते खलु अत्र किम् आरोप्यते मेरुसर्षपयोः समानपरिमाणवत्वम् आरोप्यते इदं तु कथमपि न सम्भवति इत्युक्ते असम्भाव्यं मेरुसर्षपयोः समानपरिमाणवत्वं कदापि न भवति इति कृत्वा इदं नाम तर्केण किम् आरोप्यते मेरुसर्षपयोः समानपरिमाणवत्वं स्यात् इति एवम् इदानीम् इदम् असम्भाव्यमेव इति कृत्वा एवं तर्कप्रयोगः समीचीनः नास्ति इति केषाञ्चित् नाम अत्र अस्मिन् तर्कप्रयोगे सन्तोषो नास्ति इति असम्भाव्यस्य च आरोपात् असन्तोषः क्वचित् भवेत् अपकर्षाप्रतिष्ठश्चेत् परमाणुस्तथा सति यदि परमाणुः
अपकर्षाप्रतिष्ठश्चेत् अपकर्षस्य इत्युक्ते इतोपि अपकर्षः न भवति, इतोपि अवयवः न भवति इति। तदपेक्षया अपकर्षः इति नास्ति इति। अपकर्षस्य प्रतिष्ठा तत्र क्रियते, स्थगनं तत्र क्रियते। तर्हि अपकर्ष अप्रतिष्ठश्चेत् परमाणुः अपकर्षस्य प्रतिष्ठा नाम परमाणौ अपकर्षस्य प्रतिष्ठा न क्रियते चेत् तथा सति अनन्तावयवारम्भान् मेरुसर्षभयोर्द्वयोः स्यात् तुल्यपरिमाणत्वं स्यात् इति यथा भवेत्। तत्र किम् असम्भाव्यत्वं वर्तते, तत्र च अस्य प्रमाणस्य तर्कोऽयं तस्य सिद्ध्यते इति। इत्युक्ते तत्रापि नाम तत्र असम्भाव्यं वर्तते इति कृत्वा तत्र केषाञ्चित् असन्तोषः वर्तते। अस्य प्रमाणस्य तर्कोऽयं तस्य सिद्ध्यते नाम अनेन तर्केण इदानीं किमुच्यते, साक्षात् तर्केण निश्चीयते इति नास्ति खलु। तर्केण किं भवति, एवं नाम अनिष्टापत्तिः उच्यते। एवं स्यात् चेत् एवम् अनिष्टप्रसङ्गो भवति इति। अन्यथा नाम तर्कः प्रमाणमिति नोच्यते। तर्कस्थले आरोप एव क्रियते। तर्के यदुच्यते तत् प्रमाणमिति नास्ति, तत् प्रमाणस्य अनुग्राहकं तावदेव। तर्कः प्रमाणमिति नास्ति खलु। तर्हि तर्के असम्भाव्यस्य कथने दोषो नास्ति इति। तस्य च अस्य प्रमाणस्य तर्कोऽयं तस्य सिद्ध्यते। अन्यदुक्तमिति व्यक्तं विविञ्जन् नैव मुह्यति। अन्यदुक्तं नाम तत् अस्माकं विवक्षा कुत्र इति यः जानाति तस्य मोहोद्भ्रमः न भवति। इत्युक्ते तर्के एव इत्युक्ते मेरुसर्षभयोः तुल्यपरिमाणम् अस्माभिः प्रमाणीक्रियते इति अस्माकं तात्पर्यमेव नास्ति। तत्र मेरुसर्षभयोः तुल्यपरिमाणं स्यादित्युच्यते। अयथार्थज्ञानमेव तर्कः, न तु यथार्थज्ञानं। तर्केण प्रमाणस्य अनुग्रहो भवति इत्येव उच्यते, प्रमाणं भवति इति न। तर्हि अन्यदुक्तमिति व्यक्तं विविञ्जन् यः अन्यद् नाम अस्माकं विवक्षा अन्यदेव इति यः जानाति सः न मुह्यति इति। यः विवेकवान् वर्तते तस्य मोहो न भवति इति। अन्यदुक्तमिति व्यक्तं विविञ्जन् विवेकेन जानन् यः वर्तते सः नैव मुह्यति, मोहो न भवति तस्य इति। तस्मात् तर्कप्रकारोऽयं प्रसङ्गप्रापितोऽपि सन् अत्यन्तम् उपकारी इति विस्तरात् प्रस्तुतो मया। तस्मात् तर्कविषये प्रसङ्गात् एतावत् वक्तव्यं जातं, तद् उपकारी भवति इति कृत्वा मया उक्तम् इति। तस्मात् तर्कप्रकारोऽयं प्रसङ्गप्रापितोऽपि सन् अत्यन्तम् उपकारी इति विस्तरात् प्रस्तुतो मया इति। तदेवं तर्कसहायेन भूयोदर्शनेनैव निरुपाधिकसम्बन्धो अवधार्यते। व्याप्तिदर्शनार्थं व्याप्तिनिश्चयार्थं तर्कस्य अपेक्षा वर्तते इत्यत्रैव आरब्धं। तत्र कथं सहायं भवति इत्युक्ते साहाय्यं कथं भवति इत्युक्ते भूयोदर्शनेन, तर्कसहायेन भूयोदर्शनेन व्याप्तिनिश्चयो भवति इति। भूयोदर्शनतः शक्या दृश्योपाधिनिराक्रिया अदृश्योपाधिशङ्का तु तर्कैरेव निरस्यते। भूयोदर्शनतः दृश्योपाधिनिरासः भूयोदर्शनेन भवति। अदृश्योपाधिशङ्का तु तर्कैरेव निरस्यते। अदृश्योपाधिः इत्युक्ते अनुमेयमान उपाधिः इत्याशयेन उक्तम्। अदृश्यः उपाधिः अनुमानेन निश्चीयमानः उपाधिः कथं निरसनीयः इत्युक्ते तर्कैरेव निरसनीयः। भूयोदर्शनतः अपि निरासो भवति दृश्योपाधीनाम् इति। इत्युक्ते इदानीं महानसत्वम् उपाधिः भवितुमर्हति इति शङ्का भवति खलु। इदानीं वन्यजीवयोः व्याप्तिस्थले महानसत्वम् भवति वा इति शङ्का भवितुमर्हति। तस्य निरासः भूयोदर्शनेनैव भवति। महानसे एव वन्यधूमयोः सामानाधिकरण्यं दृष्टं चेत् महानसत्वम् उपाधिर्भवति। अन्यत्रापि दृष्टं चेत् महानसत्वम् उपाधिर्नास्ति इति निश्चयः भवति। तर्हि केषाञ्चित् उपाधीनां भूयोदर्शनेन निरासः भवति, केषाञ्चित् तर्केणैव भवति इति।
इति विभागः। अतः सिद्धा व्याप्तिः। व्याप्तिविषये एव आरब्धम्। अनुमानस्थले व्याप्तिदर्शनात् अपेक्षते इत्युक्तं। तत्र व्याप्तिनिरूपणम् आरब्धं, तत्र तर्कस्य प्रसङ्गात् तर्कनिरूपणम् आरब्धं, तदेतावत्पर्यन्तं जातम्। इदानीं बौद्धास्तु बौद्धमते कथं तर्को नाम कः इत्युक्ते बौद्धास्तु तदुत्पत्तिभ्यामेव व्याप्तिसिद्धिरित्याहुः। बौद्धमते व्याप्तिः कथं सिद्ध्यति इत्युक्ते तादात्म्यमस्ति चेत्, तदुत्पत्तिः इत्युक्ते कार्यकारणभावः वर्तते चेदेव व्याप्तिरस्ति, अन्यथा व्याप्तिर्नास्ति इति। ये इत्युक्ते वह्निधूमयोर्मध्ये व्याप्तिः अथवा तादात्म्यं वा अपेक्षते, तथा सति व्याप्तिरस्ति, अन्यथा व्याप्तिर्नास्ति इति। वह्निधूमयोर्व्याप्तिर्वर्तते कार्यकारणभावसत्त्वादिति। एवं रीत्या वक्तव्यम्। यथा शिंशपात्वस्य वृक्षत्वेन व्याप्तौ तादात्म्यम्, अयं वृक्षः शिंशपात्वात् इति। शिंशपावृक्षः, अयं वृक्षः शिंशपात्वात् इति अनुमानप्रयोगः। वृक्षत्वं साध्यते शिंशपात्वं हेतुना। शिंशपा इति वृक्षः, वृक्षस्य नाम। तर्हि अयं वृक्षः शिंशपात्वात् इत्यत्र वृक्षत्वं कुत्र वर्तते? वृक्षे। तत्रैव शिंशपात्वमपि वर्तते। तर्हि तादात्म्येनैव अयं हेतुः इति। नास्ति, कार्यकारणभावः नास्ति, किन्तु अत्र अनयोः व्याप्तिर्वर्तते। वृक्षत्वशिंशपात्वयोः व्याप्तिर्वर्तते। तत्र तर्हि कः सम्बन्धः? तादात्म्यसम्बन्धः वर्तते इति। अयं वृक्षः शिंशपात्वात्, एवं तादात्म्यं वर्तते इति। सामानाधिकरण्यमिति न वक्तव्यं। कुतः इत्युक्ते सामानाधिकरण्यं तादात्म्यं विनापि सम्भवति खलु। वक्तुं शक्यते, किन्तु सामानाधिकरण्ये तात्पर्यं नास्ति। तादात्म्यमस्ति वा इत्यत्रैव तात्पर्यं। सामानाधिकरण्यम् अस्ति वा नास्ति वा इत्यत्र तात्पर्यं नास्ति। कुतः? सामानाधिकरण्ये सति व्याप्तिर्वर्तते इत्युक्ते बहुत्र इति वक्तुं शक्यते। शिंशपात्वस्य वृक्षत्वेन व्याप्तौ तादात्म्यं, धूमस्य अग्निना व्याप्तौ तदुत्पत्तिः कार्यकारणभावः इति अत्र व्याप्तिर्वर्तते इति यद् बौद्धैरुच्यते तत् समीचीनं नास्ति। तन्न रोहिण्यासक्त्योर्व्याप्तौ तदुभयाभावात् इत्युक्ते कृत्तिका उदयः रोहिण्युदयः इति। रोहिणीनक्षत्रः नक्षत्रस्य एवं कृत्तिकानक्षत्रस्य च अत्र नाम रोहिणीनक्षत्रस्य उदयः अनुमीयते। उदयम् इति वा? उदयः एवम् इत्युक्ते अद्य कृत्तिका वर्तते चेत् श्वः रोहिणी भवति इति अनुमीयते। तत्र इदानीं कृत्तिका उदयस्य रोहिण्युदयेन सह व्याप्तिर्वर्तते, किन्तु कृत्तिका उदयः रोहिण्युदयस्य कारणं वा अथवा अनयोः तादात्म्यं वा नास्ति। अनयोर्मध्ये नाम कृत्तिका उदय रोहिण्युदयोर्मध्ये कार्यकारणभावो वा नास्ति, तादात्म्योपि नास्ति। कार्यकारणभावः अस्ति इति वक्तुं न शक्यते। कृत्तिका उदयः रोहिण्युदयस्य कारणमित्यस्ति वा? नास्ति। तथापि अनुमातुं शक्यते। अद्य कृत्तिका उदयः जातः इति कृत्वा श्वः रोहिण्युदयः भवति इति अनुमीयते। तर्हि तत्र व्याप्तिरस्ति, किन्तु अनयोर्मध्ये तादात्म्यं वा तदुत्पत्तिः कार्यकारणभावो वा नास्ति चेदपि तत्र व्याप्तिर्वर्तते इति कृत्वा एवं व्याप्तिसिद्धिः इति। नाम तादात्म्य तदुत्पत्तिभ्यां व्याप्तिसिद्धिः इति यद् उच्यते तत् सम्यक् नास्ति इति। कृत्तिकोदय रोहिण्यासक्त्योः व्याप्तौ तदुभयाभावात्, तस्मात् निरुपाधिकत्वावधारणादेव व्याप्तिसिद्धिः। निरुपाधिकत्वं निश्चेतव्यं।
अन्यथा व्याप्तिसिद्धिर्न भवति। यत्र निरुपाधिकत्वं निश्चीयते तत्र सर्वत्र व्याप्तिसिद्धिर्भवत्यपि इति। इदानीम् अत्र स्थापयामः। अग्रे व्याप्ति ग्रहणविषये गच्छति। अस्तु।